अथ मङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ताधनप्रदः स्थिरासनो महाकाय सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च कृपाकरः धरात्मजः कुजो भूमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेकर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् दृणन्न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्वसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तञ्च मङ्गलं प्रणमाम्यहं स्तोत्रम् अङ्गारकस्यैतत् पठनीयं सदा दारुभिः न तेषां बहुमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल तवां नमामि ममाशेष मृणमाशो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ने ह्यपवृत्तवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्र दुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं दृष्टो हरसितक्षणात् विरिञ्चिशक्रविष्णूनां मनुष्याणां तु काकथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान्देहि धनन्देहि तवामस्मि शरणं गतः ऋणादिदारिद्र्युःखेन शत्रूणाञ्च भयात्पतः एभिरदवादशभिलोकैर्यस्त्वौती च धरासुतं महतीयं श्रियमाप्नोति यपरो धनदो युवा श्रीस्कन्धपुराणे भार्गवप्रोवक्तं नृणमोचकमङ्गलस्तोत्रम्